सरस्वती नमस्तुभ्यं वरदे कामरूपिणि कार्यक्रमारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अयि अध्ययनशीलाः संस्कृतकार्यक्रमेभ्यः दत्तावधानाः विद्वांसः श्रोतारः, संस्कृतजगतः प्रसिद्धे एतस्मिन् साप्ताहिकी कार्यक्रमे अहं ऋचा झा सादरं सश्रद्धं च भवतां समेषां स्वागतं करोमि। प्रियाः श्रोतारः, जानन्ति एव भवन्तः यत् साप्ताहिकी कार्यक्रमस्य प्रत्येकस्मिन् अङ्के ज्ञानवर्धनाय प्रस्तूयते सुभाषितमेकम्। न केवलं ग्रन्थाधारितस्य ज्ञानस्य वर्धनाय अपि तु अनुभववर्धनाय अत्यन्तम् उपयोगि भवति एतत् सुभाषितम्। आगच्छन्तु तर्हि शृण्मः अस्य कार्यक्रमस्य प्राणभूतम् अद्यतनं सुभाषितम्, यच्च प्रस्तौति अस्माकं सहयोगिनी निधिः तिवारी। यस्य कृत्यं न विघ्नन्ते शीतमुष्णं भयं रतिः समृद्धिरसमृद्धिर्वा स वै पण्डित उच्यते। अहो, अति सुन्दरम्। अयि श्रोतृवृन्दाः, सम्प्रति अग्रेसरामः प्रसङ्गप्रभागं प्रति, यत्र अद्य भावपूर्णं स्तवनं विदधाति अस्मदीयः सहयोगी नरेन्द्रदत्तसेमवालः। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणम् मम दीनबन्धो। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति। सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो। तस्मात् त्वमेव शरणं मम दीनबन्धो। अद्भुतं खलु श्रीहरिशरणाष्टकम्। सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकवृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति सुषमा कुमारी। प्रधानमन्त्रिणा नरेन्द्र मोदिना गुयाना देशीय संसदः विशिष्ट सत्रं सम्बोधितम्। श्रीमोदिना प्रतिपादितं यत् भारत गुयानायाः देशयोर्मध्ये सम्बन्धाः विशिष्ट स्तरीयाः सन्ति। रक्षामन्त्रिणा राजनाथ सिंहेन अमेरिकायाः प्रतिरक्षामन्त्रिणा लॉयड ऑस्टिन देशयोर्मध्ये पारस्परिक रक्षासम्बद्ध प्रगतेः चर्चा सञ्जाता अस्ति। चाइना मास्टर्स बैडमिंटन प्रतिस्पर्धायां लक्ष्य सेन एकल प्रतिस्पर्धायां चिराग शेट्टी सात्विक साईराज रेकी रेड्डी च संयुक्त युगलयोः प्रतिस्पर्धायां प्रागोपान्त्यचक्रं प्रविष्टाः सन्ति। प्रियाः श्रोतारः, साप्ताहिकी वार्ताभिः जागतिक घटना विषये ज्ञात्वा अनन्तरं
पुनः उपस्थिताहं ज्ञानविज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारमादाय अस्माभिः साकं संवादाय उपस्थितो अस्ति अस्माकं सहयोगिना युवराज भट्टराई इत्यनेन सह जवाहरलाल नेहरू विश्वविद्यालयस्य आचार्यः प्रोफेसर कृष्णमोहन पाण्डेय वर्यः। नमो नमः। अद्य अस्माभिः साकम् उपस्थितः अस्ति जवाहरलाल नेहरू विश्वविद्यालयस्य संस्कृत एवं प्राच्यविद्या अध्ययन संस्थानस्य आचार्यः उपनिषत् शास्त्राणां वैदिकग्रन्थानां च मूर्धन्यमनीषी अथ च विश्वप्रसिद्धायाः संस्कृतभारतीति संस्थायाः दिल्ली प्रान्तस्य प्रचारप्रमुखः प्रोफेसर कृष्णमोहन पाण्डेय महोदयः। मान्य महोदय, स्वागतमस्ति भवतः संस्कृत साप्ताहिकी कार्यक्रमे। नमस्ते महोदय। युवराज महोदयः, भवतः अपि धन्यवादं करोमि यत् भवन्तः अद्य माम् आहूतवन्तः। अस्तु आचार्यवर, भवान् खलु उपनिषद्कोविदः, अतः अहं ज्ञातुमिच्छामि यत् उपनिषदां महत्त्वं किमस्ति भारतीयदर्शने। वैदिक विचाराणां यत्किमपि तत्त्वम् एवं यत् ग्रहणीयं तत् सर्वम् उपनिषत्सु वर्णितमस्ति। एवं अतः उपनिषत्सु ये केऽपि विचाराः सर्वजनेभ्यः आगताः सन्ति, तेषां विचाराणाम् एव सम्यक्तया अन्वेषणं कृत्वा सर्वेषु दर्शनेषु तस्य प्रसारः अस्ति। एवम् अतः यत् उपनिषद् ज्ञानं भवति तेन सर्वविधदर्शनस्य ज्ञानमपि भवति। एवम् अतः उपनिषद् साहित्यम् इदानीं सर्वोत्तमं वक्तुं शक्यते। एवम् अस्तु, तर्हि साररूपम् अस्ति सर्वेषाम्। आम्, अन्यत्र दर्शनेषु अपि उपनिषद् वर्णनमेव। तदेव यत्किमपि तत्र तात्विकं चिन्तनम् एवं तदेव अन्यानि दर्शनानि तत्र प्रस्तुवन्ति। एवम् अस्तु, तर्हि महोदय, श्रीमद्भगवद्गीता अपि उपनिषद् ग्रन्थानां साररूपा अस्ति इति विदितचरमेव। अहं बोद्धुमिच्छामि यत् गीतायां भगवतः श्रीकृष्णस्य उपदेशानां मुख्यसन्देशः कोऽस्ति। बहुत सुन्दरं भवता पृष्टं। वस्तुतः भगवद्गीतायां मनुष्यस्य कर्मणि प्रवृत्तिः भवेत्। एवं यस्य यद् दायित्वं तस्मिन् दायित्वे सः सर्वथा मनसा युक्तः भवेत्। एवं तदर्थं भगवता कृष्णेन अर्जुनाय एतत् सर्वं दत्तम्। अतः सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः इति यद् वाक्यम् आगच्छति, अनेन वाक्येन ज्ञायते यत् उपनिषत्सु ये केऽपि विचाराः यानि कानि तत्त्वानि अस्माकं जीवनाय उत्तमानि सन्ति, तानि सर्वाणि तत्त्वानि भगवद्गीतायाम् उक्तानि सन्ति। अतः अर्जुनः स्वकर्मणि स्वमनसा युक्तः भवेत्। तदर्थं भगवता कृष्णेन तत्र तादृशं सर्वं प्रतिपादितम्। तर्हि वयमपि तत्र कर्मणि प्रवृत्ताः भवेम इति। निश्चयेन। अस्तु मान्यवर, संस्कृतशास्त्रेषु आत्मसाक्षात्कारस्य अवधारणा भृशं प्रतिपादिता अस्ति। तद्विषये किमपि प्रोच्यतां श्रोतृजनेभ्यः। निश्चयेन एतत् अत्यन्तम् आवश्यकम्। कारणं यावत् स्वस्य ज्ञानं नास्ति तावत् मम कर्म किम् इति ज्ञानं न भवति। सत्यम्। अहं कुत्र जन्म प्राप्तवान्, कस्मिन् कुले, कस्मिन् परिवारे, कस्मिन् राष्ट्रे, एतस्य ज्ञानम् आदौ आवश्यकम्। सत्यम्। पुनश्च मम कार्यं किं, मम दायित्वं किं, यस्मिन् दायित्वे भवति जनाः तस्य बोधः आवश्यकः। यावत् तस्य बोधः न भवति तावत् स्वकर्मणि प्रवृत्तिरपि न भवति। अतः जनाः यदि स्वं ज्ञातुम् इच्छन्ति चेत् उपनिषत् शरणमेव आवश्यकम्। कारणं यस्तु सर्वाणि भूतानि आत्मन्येवानुपश्यति। यावत् सर्वभूतानाम् अनुभूतिः स्वस्मिन् न भवति, स्वस्मै न भवति, तावत् तैः सार्धं तादृशः व्यवहारः अपि न भवति। अतः यदि अहं जानामि कि भवान् मम मित्रं, कार्यम् अहं करोमि। यदि शत्रुभावः भवति तदृशं व्यवहारम् अहं न। सर्वेषु आत्मभावः एव पनीयः भवति। तेन आत्मबोधः भवति, आत्मसाक्षात्कारः भवति। आत्मनः कार्यं किं भवति? आत्मनः कार्यं भवति प्राणानाम् उत्पत्तिः, आत्मनः कार्यं भवति बुद्धिः उत्पत्तिः, आत्मनः कार्यं भवति मनसः उत्पत्तिः, इन्द्रियाणाम् उत्पत्तिः। एतेषां सर्वेषां जनकः आत्मा एव भवति। स आत्मा एव सर्वान् स्वकर्मणि प्रेरयति। एते इन्द्रियाणि एतानि सर्वाणि स्वस्वकर्मणि यदा प्रवृत्तानि भवन्ति तदा मनः एतेषां नियन्त्रणं करोति।
तेन किं भवति कर्मणि प्रवृत्तिः। तो सर्वेषां प्रेरकः स आत्मा एव भवति। अतः आत्मा विषयकं यद् ज्ञानं तदवश्यं करणीयमेव। अस्तु, धन्यवाद अस्मै उत्तराय। अथ च उपनिषत्सु आत्मनः अतिरिच्य वर्णितस्य ब्रह्मणः परमात्मनश्च मध्ये कीदृशः सम्बन्धः प्रतिपादितः अस्ति, तद्विषये अपि प्रतिपाद्यताम्। निश्चयेन बृहदारण्यकोपनिषदि एतस्मिन् सन्दर्भे प्रायः चतुर्थ अध्याये चतुर्थ ब्राह्मणे एवम् एतस्मिन् सन्दर्भे बहु सुन्दरम् उक्तं। तत्र अयम् आत्मा ब्रह्म, एवम् आत्मा एव ब्रह्म तत्र। पुनश्च अयम् आत्मा विज्ञानमयः, अयम् आत्मा प्राणमयः, अयम् आत्मा मनोमयः, अयम् आत्मा चक्षुमयः, अयम् आत्मा श्रोत्रमयः, अयम् आत्मा क्रोधमयः, अयम् आत्मा अक्रोधमयः, अयम् आत्मा तेजोमयः, अयम् आत्मा अतेजोमयः। इत्युक्ते अयम् आत्मा सर्वमयः। यदि अयं भावः मनसि आगच्छति चेत् आत्मा परमात्मा उभयोर्मध्ये तथैव सम्बन्धः। यथा समुद्रस्य जलं चषकस्य जलम्, यत् चषकस्य यत् जलं तदेव आत्मा, यत् समुद्रस्य जलं तदेव परमात्मा। उभयोर्मध्ये तेषां गुणः समानः एव। अस्तु अस्तु कृष्णमोहन वर्य, वयं जानीमो यत् पाश्चात्य संस्कृतिः आत्मकेन्द्रिता बुद्धिवादेन भौतिकवादेन च प्रभाविता वर्तते। अपरत्र च भारतीय संस्कृति तेन त्यक्तेन भुञ्जीथा इत्युदीर्य भौतिकविलासिताम् आत्मकेन्द्रिततां च प्रतिषेधति। तो अस्मिन् विषये किमस्ति भवतः अभिमतम्? किमस्ति, पाश्चात्यानां यद् दर्शनम् उत वा यद् रिलिजन् शब्दः आगच्छति एवं तेन बहु भेदः अत्र आगतः। भारतीयानां तत्र रिलिजन् न भवति, अत्र धर्मः एव केवलम्। एवं तद्धर्मेण किं, तद्धर्मेण यस्ति ईश्वरस्य एषा सृष्टिः। सत्यं। तत्सृष्टिः यदि ईश्वरस्य तर्हि वयमपि ईश्वरस्य एव। सत्यं। तत्सृष्ट्यां सर्वत्र कणे कणे स ईश्वरः विद्यमानः। एवं यदि एवम् अस्ति तर्हि वस्तुषु अपि ईश्वरः, शरीरे अपि ईश्वरः, यत् मयि अपि ईश्वरः, ते अहम् एव स्वस्य वस्तूनि खादामि, तस्य भोजनं करोमि अथवा उपयोगं करोमि। अत एव भक्ताः वदन्ति तदीयं वस्तु गोविन्द तुभ्यमेव समर्पये। ईश्वरस्य वस्तु ईश्वराय दीयते। माने तदेव ब्रह्मार्पणं ब्रह्महवि अपि तदेव, निश्चयेन तदेव ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। एतद् यद् वाक्यमस्ति तत् केवलम् ईश्वरस्य वस्तु ईश्वराय अर्पितं भवति। एवं अस्तु। किन्तु पाश्चात्याः एवं न चिन्तयन्ति। पाश्चात्याः चिन्तयन्ति प्रकृतौ यानि वस्तूनि सन्ति केवलम् उपयोगाय भोगाय एव सन्ति। अस्माकं जीवनं अस्माकं सिद्धान्तः तादृशाः न सन्ति यत् तेन त्यक्तेन भुञ्जिताः। यद् आवश्यकं तदेव ग्रहणीयं, यद् अनावश्यकं तत् अन्येभ्यः त्यक्तव्यम्। अन्ये स्वीकरिष्यन्ति यदि तेभ्यः आवश्यकम्। अस्तु आचार्यवर, भवता संवादाय नैजः बहुमूल्यः समयः कल्पितः, तदर्थं भवते भूरि भूरि धन्यवादाः। वयम् आशास्महे यद् अस्माकं श्रोतारः भवतः विचारैः नूनमेव प्रेरिताः भविष्यन्ति। निश्चयेन अहमपि बहु आनन्दितः यत् भवादृशाः जनाः माम् आहूतवन्तः। आकाशवाण्यां विचारप्रस्तावनार्थम् अवसरः यः कल्पितः तदर्थं समस्तमपि आकाशवाणी दलं धन्यवादैः सभाजयामि। नमो नमः, धन्यवादः। नमो नमः महोदय। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चप्रचमेव लाभान्विताः भविष्यन्ति। अयि रसिकाः श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। राजधान्यां नवदिल्ल्याम् एधमानां प्रदूषणसमस्यां निध्याय श्रीलालबहादुरशास्त्री केन्द्रीय संस्कृत विश्वविद्यालयेन बुधवासरे नो व्हीकल डे इति वाहनरहितदिवसः आमानितः। अत्रावसरे विश्वविद्यालयपरिसरे वाहनप्रवेशः निषिद्धः आसीत्। नवदिल्लीस्थेन केन्द्रीय संस्कृत विश्वविद्यालयेन 14 युवमहोत्सवः आमानितः। अयं महोत्सवः विश्वविद्यालयस्य पुरीस्थिते सदाशिवपरिसरे शनिवासरे पूर्णो जातः। उत्तरप्रदेशस्य कुशीनगरजनपदस्य हाटानगरे श्रीनाथसंस्कृतमहाविद्यालये
महर्षि सान्दीपनि वेदविद्या प्रतिष्ठानेन 3 दिवसीया अखिल भारतीय वैदिक संगोष्ठी समायोजिता। सोमवासरात् बुधवासरं यावत् सञ्जातायां संगोष्ठ्यां विद्वद्भिः नैके विषयाः परिचर्चिताः। अयि संस्कृत समाराधिकाः अद्य बालवल्लरी प्रभागे डॉक्टर साधना शर्मणा प्रस्तूयते एका कथा। बालाः, अद्य अहं स्वकल्पिताम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति संविधानस्य बलम्। कस्मिंश्चित् ग्रामे रोहित नाम्ना 10-वर्षीयः बालकः निवसति स्म। सः तेजस्वी किन्तु निर्धनकुटुम्बतः, संसाधनहीनः, दुर्बलश्च आसीत्। विद्यालये सहपाठिनः तस्य सदा उपहासं कुर्वन्ति स्म। शनैः शनैः रोहितस्य आत्मविश्वासः हीनः अभवत्। सः विद्यालयगमनात् प्रमादं करोति, किन्तु परिजनाः बलेन तं विद्यालयं प्रेषयन्ति स्म। किन्तु तस्य मनः पठने न आसीत्। एतत् अवलोकयन्ती शिक्षिका एका कक्षायाम् आगत्य वदति, अद्य मम पाठस्य विषयः अस्ति संविधानस्य अधिकारः। रोहितः ध्यानं न ददाति। सा पुनः वदति, भारतीयं संविधानं निर्धनस्य धनिकस्य च कृते समानं, सर्वेभ्यः समानम् अधिकारं ददाति। रोहितः वदति, किन्तु प्रौढानां, बालानां किम्? शिक्षिका वदति, सन्ति अधिकाराः बालानां कृते च, यथा शिक्षायाः अधिकारः, सम्मानस्य च अधिकारः। उत्तरं रोहिताय रोचते। गमनकाले रोहितः शिक्षकया सह मिलति। रोहितः पृष्टवान्, किम् अहम् अपि अधिकारवान्? शिक्षिका स्मितं कृत्वा उक्तवती, नूनं तव अधिकारः अस्ति वत्स, किन्तु प्रयोगः करणीयः। रोहितः पृच्छति, कथं? सा वदति, यः यः तव उपहासं करोति तं स्मारय यत् त्वं स्वतन्त्रः समानश्च। अन्यस्मिन् दिने विद्यालये रोहितः आत्मविश्वासेन सह सहपाठिभिः सह उक्तवान् यत् मम उपहासं कर्तुं कोऽपि अधिकृतः नास्ति। संविधानं मां समानम् अधिकारं ददाति। इत्थं सः स्वस्य स्वाभिमानं पुनः प्राप्तवान्। बालाः, स्वाभिमानेन सह जीवनं शिक्षयति अस्माकं संविधानम्। अतः संविधानं पालनीयं, संरक्षणीयं च। संविधान दिवसस्य अग्रिमशुभकामनाः। जयतु संविधानं, जयतु भारतं। जय हिन्द। अहो, नूनमेव अनया कथया बालाः उपकृताः भविष्यन्ति। प्रियाः सहृदयाः श्रोतारः, बालवल्लरी प्रभागान्तर्गतम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र अस्माकं सहयोगिनी मुदिता वेतालः श्रावयति संस्कृत, हिन्दी, मराठी भाषासु नानाविध वाक्यानि। प्रथमं वाक्यमस्ति, भारतं जगतः दीर्घतमं गणतंत्रम् अस्ति। पहला वाक्य है, भारत विश्व का विशालतम गणतंत्र है। मराठी में, भारत विश्वात सर्वात मोठे प्रजासत्ताक राज्य आहे। द्वितीयं वाक्यमस्ति, भारतीय गणतंत्रस्य मूलं संविधानं वर्तते। दूसरा वाक्य है, भारतीय गणतंत्र का मूल संविधान है। मराठी में, भारतीय प्रजातंत्राचे मुळात संविधान आहे। तृतीयं वाक्यमस्ति, भारतीय संविधानस्य रचना 1949 वर्षे नवंबर मासस्य 26 दिनांके अभवत्। तीसरा वाक्य है, भारतीय संविधान की रचना 26 नवंबर 1949 में हुई। मराठी में, भारतीय संविधानाची रचना 26 नोव्हेंबर 1949 ला झाली। धन्यवादाः। अहो, सम्यक्, भवत्यै साधुवादाः। अयि श्रोतृजनाः, अधुना तु कालः समायातः प्रस्थानवेलायाः। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकमङ्कमादाय पुनः उपस्थास्यामहे। तावत्पर्यन्तं भवन्तः सर्वे स्वीयजिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकं ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।